Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Srimad Bhagavad Gita. The Bhagavad Gita encourages us to live life with purity, strength, discipline, honesty, kindness, and integrity in order to find our purpose and to live it fully. 10th chapter Vibhuti Yoga, that is, Yoga of the Divine Manifestation. One who reads, his strength and intellect will increase. Aksharana Makarosmi Dvandva Samasi Kasyacha Ahame Vakshayah Kalo Dataham Vishvato Mukah. Aksharana Makarosmi Dvandva Samasi Kasyacha Ahame Vakshayah Kalo Dataham Vishvato Mukah. Aksharanamakarosmi dvandvasamasika cha ahamevakshaya kalo dataham vishvato mukah. Mrityuhu sarva haraschaha mrudbhavascha bhavishyatam kirtihi shrivacha narinam स्मृतिर्मेधा धृतिः क्षमा. मृत्युः सर्वहरश्चाह मृद्भवश्च भविष्यतां कीर्तिः श्रीवाच नारीणां स्मृतिर्मेधा धृतिः क्षमा. मृत्युः सर्वहरश्चाह मृद्भवश्च भविष्यतां कीर्तिः श्रीवाच नारीणां स्मृतिर्मेधा धृतिः क्षमा. बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोः मृदूनां कुसुमाकरः. बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोः मृदूनां कुसुमाकरः. बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोः मृदूनां कुसुमाकरः. द्यूतं चलय तामस्मि तेजस्तेजस्वी नामहं जयोस्मि व्यवसायोस्मि सत्वं सत्त्ववतामहं. द्यूतं चलय तामस्मि तेजस्तेजस्वी नामहं जयोस्मि व्यवसायोस्मि सत्वं सत्त्ववतामहं. द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोस्मि व्यवसायोस्मि सत्वं सत्त्ववतामहं. ऋष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः. ऋष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः.
वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुसना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तूद्देशतः प्रोक्तो विभूतेर्विस्तरो मया नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तूद्देशतः प्रोक्तो विभूतेर्विस्तरो मया नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमधूर्जितमेव वा तत्तेवावगच्छत्वं मम तेजोस सम्भवम् यद्यद्विभूतिमत्सत्त्वं श्रीमधूर्जितमेव वा तत्तेवावगच्छत्वं मम तेजोस सम्भवम् यद्यद्विभूतिमत्सत्त्वं श्रीमधूर्जितमेव वा तत्तेवावगच्छत्वं मम तेजोससम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्न मेकांक्षेण स्थितो जगत् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्न मेकांक्षेण स्थितो जगत् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्न मेकांक्षेण स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम
दशमोऽध्यायः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्ग बिन्दु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष नारायण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.